मेरा नाम भानुश्री दरवेश है। आज मेरा दूसरा दिन है, तो आज मैं योगा करूँगी। मैं भगवान का नाम लेके शुरू करती हूँ। ओम वक्रतुंड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु देव सर्वकार्येषु सर्वदा। ओम नमो गणपताय नमः। ओम नमो लक्ष्मी देवाय नमः। ओम शुभं करोति कल्याणम् आरोग्यं धन संपदा शत्रुबुद्धि विनाशाय दीपज्योति नमोस्तुते। दीपज्योति परब्रह्मा दीपज्योति जनार्दना दीपो हस्तो मे पापं संध्यादीता नमस्तुते। संध्यादीता नमस्तुभ्यं संध्यादीता जनार्दना। ओम शांति शांति शांति।